नियतिकृत नियम रहितां लादैकमयीमनन्य परतंत्रां नवरस रुचिरां निर्मितिम् आदधति भारती कवेर्जयति। गतदिने रूपकस्य यह भेदः वर्तते सांगम इति। तस्य समस्त वस्तु विषय रूपः यह भेदः तस्य उदाहरणं ज्योत्स्ना भस्मच्छुरण धवला इत्यादि पद्यम् उक्तम्। अत्र रात्रिकापालिकी इति उक्तम्। तत्र संदेहः जातः यत् यदि उपमित समासः स्वीक्रियते तर्हि पूर्व पदार्थस्य प्राधान्यं भवति कापालिक्या सदृशी रात्रिः द्वीपात् द्वीपं भ्रमति इति अर्थः स्यात्। यदा तु मयूरव्यंजकादिः समासः तदा रात्रि रूपा कापालिकी भ्रमति। अत्र उत्तर पदार्थस्य कापालिक्याः प्राधान्यं विशेष्यता भवति। अतः अत्र उपमा स्वीकरणीया अथवा रूपकं स्वीकरणीयम् इति संदेहः भवति। यत्र एवं संदेहः तत्र उपमारूपकयोः संकरः स्वीक्रियते। तो उपमारूपकयोः संकरस्तु नास्ति तर्हि तत्र काव्यप्रकाशकृता समाहितम् अंतर्धानव्यसनरसिका इति विशेषणं वर्तते। अंतर्धानव्यसनरसिकत्वं यः धर्मः अस्ति स वस्तुतः कापालिक्याम् एव अन्वेति। अतः अंतर्धान व्यसन रसिकत्वम् अत्र मयूरव्यंजकादि समासस्य तत्प्रयुक्त रूपकालंकारस्य साधकं वर्तते। यत्र तु साधकं बाधकं वा किंचित अन्यत् न भवति तत्रैव संकरः स्वीकरणीयः। यथा केनचित् उच्यते मुखपंकजं शोभते। अत्र मुखरूपं पंकजं शोभते इत्यपि वक्तुं शक्यते। एवं पंकज सदृशं मुखं शोभते। अत्र शोभन कर्तृत्वं मुखे पंकजे च बाधितं
नास्ति। अतः एतादृशे स्थले उपमारूपकयोः संकरः स्वीकरणीयः भवति। शोभनकर्तृत्वस्य उभयत्र संभवात् उपमायाः परित्यागे रूपकस्य परिग्रहे रूपकस्य परित्यागे उपमायाः परिग्रहे वा किमपि निमित्तं कारणं नास्ति। किन्तु यदि एवं उच्यते यत् एकं वाक्यं वर्तते, पादाम्बुजं भवतु वो भविकाय शीघ्रं भविकाय मंजू मंजीर सिंजित मनोहरमंबिकायाः। अंबिकायाः पादाम्बुजं युष्माकं कल्याणाय भवतु। तत्पादाम्बुजं कीदृशम् अस्ति? मंजु मंजीर सिंजित मनोहरं वर्तते। मंजुः सुंदरः मंजीरः अस्ति नूपुरः। तेन नूपुरेण मनोहरं यत् वर्तते पादाम्बुजम्। मंजु मंजीर सिंजित मनोहरत्वरूपः यः धर्मः अस्ति स अम्बुजे कमले न संभवति अपितु पादे एव संभवति। अतः मंजु मंजीर सिंजित मनोहरत्वम् अत्र उपमायाः साधकं भवति, रूपकस्य बाधकं च भवति। अतः वाक्यार्थः संपद्यते मंजु मंजीर सिंजित मनोहरः अम्बुज सदृशः भगवत्याः भवान्याः यः पादः सः भवतां भविकाय कल्याणाय भूयात्। एवं क्वचित् एतादृशे स्थले उपमायाः साधकं भवति, रूपकस्य बाधकं च भवति। क्वचिच्च रूपकस्य साधकं भवति, उपमायाः एव बाधकं भवति। ज्योत्स्ना भस्मच्छुरणधवला इत्यत्र अंतर्धान व्यसन रसिकत्वधर्मः उपमायाः बाधकः अस्ति, रूपकस्य साधकः अस्ति। अतः यत्र उपमारूपकयोः संकरस्य शंका न कर्तव्या। योगिनी एव अंतर्भवति। अंतर्धानकर्तृत्वं तस्यामेव संभवति, न तु रात्रौ। रात्रौ यद्यपि चोराणाम् अंतर्धानं संभवति, चौरान्तर्धानस्य अधिकरणं रात्रिः भवितुम् अर्हति, किन्तु अंतर्धानकर्तृत्वं रात्र्यां न संभवति। इदमेव प्रतिपादितम् अत्र पादत्रये अंतर्धान व्यसन रसिकत्वं
आरोपित धर्मः एव इति रूपक परिग्रहे साधकम् अस्ति इति तत्संकरा शंका न कर्तव्या। तस्य रूपकस्य उपमया सह संदेह संकरस्य आशंका न विधेया इति गतदिने प्रतिपादितं। तदेवात्र पुनः स्मरणार्थम अवादि उक्तम। एवं समस्त वस्तु विषयः जः वर्तते रूपकालंकारः तस्य भेदद्वयं भवति। एकः भेदः भवति यत्र सर्वे आरोपाः श्रौताः भवन्ति शब्द प्रतिपाद्याः भवन्ति। यथा पूर्वोक्ते पद्ये भस्म शब्देनैव आरोपः एवं अस्थि शब्देनैव तारकासु आरोपः कापालिकी शब्देनैव रात्रौ आरोपः भवति। अपरः अयं समस्त वस्तु विषयः रूपकालंकारः एक देश विवर्ती वर्तते उच्यते। एक देश विवर्ती रूपकम् यत्र आरोप्यमानाः केचन आरोप्यमानाः उपमान पदार्थाः शब्देन उक्ताः भवन्ति केचन च अर्थवशात् उन्नेयाः भवन्ति। अर्थवशात् स्वयमेव ज्ञातव्याः भवन्ति। तत्र एक देशे आर्थ देशे विशेष रूपेण वर्तनात् विशेष रूपेण चिंतया प्रतिपद्यमानत्वात् एक देश विवर्ति रूपं भवति। रूपकस्य एकस्मिन् देशे विवर्तनं विशेष रूपेण वर्तनम्। अत्र विशेष रूपेण वर्तनं कैश्चित् व्याख्याकारैः शब्देन उपात्ते आरोपे स्वीकृतं क्वचन च अर्थात् सिद्धे आरोपे स्वीकृतम्। एतत् अन्यत् वर्तते। किन्तु इदम् अवधातव्यं भवति यत्र केचन उपमान पदार्थाः ये उपमेये आरोप्यन्ते ते शब्देनैव बोधिताः भवन्ति। केचन कश्चन वा उपमान पदार्थः शब्देन बोधितः न भवति। अर्थवशात् सकल्पनीयः भवति। तत्र एक देश विवर्ति रूपकं भवति। तदेव उच्यते श्रौता आर्थाश्च ते श्रुतात् शब्दात् आगताः अथवा अर्थात् आगता आर्थाश्च ते आरोपाः भवन्ति। तो यस्मिन् रूपके
ते आरोपाः श्रौताः आर्थाश्च भवन्ति तत्रूपकम् एकदेश विवर्ति उच्यते। अस्यैव कारिकावाक्यस्य वृत्तिः लिख्यते। केचित् आरोप्यमाणाः उपमानभूताः पदार्थाः शब्दोपात्ताः शब्देन बोधिताः केचित् अर्थसामर्थ्यात् अवसेयाः निश्चेयाः इति एकदेशविवर्तनात् एकदेशे रूपकस्य अवयविनः एकः यः देशः वर्तते एकः यः अवयवः वर्तते तस्मिन् एकस्मिन् अवयवे विशेषरूपेण वर्तनात् अत्र विशेषरूपेण वर्तनात् तर्हि कुत्र यत्र शब्दमुखेन शब्देन आरोपः स्फुटः भवति अतः विशेषरूपेण शब्दांशे शब्दोपात्तारोपांशे विशेषरूपेण वर्तमानात् सः रूपकालंकारः एकदेश विवर्ति उच्यते। और एकांशे उपमान पदार्थस्य प्रतीयमानत्वात् अर्थात ज्ञायमानत्वात् विशेष रूपेण तत्र रूपस्य वर्तमानत्वात् एकदेश विवर्ति रूपकम् उच्यते। एवं द्विधा व्याख्यानं वर्तते। रूपकं वर्तते अवयवी अस्य रूपकस्य अंशौ स्तः द्वौ आरोपौ एकः आरोपः शब्देन उपात्तः भवति एकः आरोपः अर्थेन उपात्तः अर्थेन निश्चेयः भवति। अतः द्विधा व्याख्यानं कृतं यत् शब्दारोपांशे शब्दप्रयोगात् स्फुटतया प्रतीत्या विशेष रूपेण रूपकं भवति। अतः एकदेश विवर्ति रूपकम्। पुनः अन्यैः व्याख्यातम् अर्थः यत्र आरोपः तत्र अर्थस्य विशेष रूपेण निश्चेयत्वात् उपमानभूतस्य अर्थस्य विशेष रूपेण निश्चेयत्वात् अर्थतः ज्ञायमानत्वात् तत्रैव अर्थारोपांशे एव एकदेशे रूपकस्य विशेषेण वर्तनं स्वीकरणीयम्। अतः एकदेश विवर्तित्वम् अस्य रूपकस्य भवति। यद्भवतु एकदेश विवर्ति रूपकं भवति यत्र कश्चन आरोपः शब्दोपात्तः भवति उपमान पदार्थः यत्र शब्देन बोधितः तत्र शब्दोपात्तः आरोपः और यत्र उपमान पदार्थः अर्थेन बोधितः भवति तत्र अर्थः आरोपः भवति। एतादृशे स्थले एकदेश विवर्ति रूपकं भवति। तत्र उदाहरणं दीयते। जस्सरणन्ते उरये करे
कुनन्तस्य इत्यादि प्राकृतगाथा वर्तते। अस्याः प्राकृतगाथायाः संस्कृतच्छाया अस्ति। यस्य रणान्तःपुरे करे कुर्वतः मण्डलाग्रलतां रससम्मुख्यपि सहसा पराङ्मुखी भवति रिपुसेना। अत्र कस्यचित् राज्ञः शौर्यं वर्ण्यते युद्धे कि युद्धे यदा एष राजा करे खड्गं गृहीत्वा गच्छति तदा वीररसेन योद्धुं सम्मुखे आगतापि शत्रुसेना पराङ्मुखी भवति। यावदयं राजा खड्गपाणिः सन् युद्धे न प्रविशति तावदेव युद्धस्थले आगताः रिपुसैनिकाः अथवा आगता रिपुसेना रसेन वीररसेन प्रेरिता वीरतया प्रेरिता रिपुसेना स्थिता भवति सोत्साहा भवति। यदा तु अयं राजा प्रविशति तस्य हस्ते खड्गम् एषा रिपुसेना पश्यति तदा सा पराङ्मुखी भवति पृष्ठं दर्शयन्ती पलायते इति अभिप्रायः अस्ति अस्य। अतः यस्य राज्ञः कीदृशस्य राज्ञः तमण्डलाग्रलतां करे कुर्वतः करे हस्ते धारयतः किं मण्डलाग्रलतां मण्डलाग्रः खड्गः उच्यते। तत्र खड्गे लतायाः आरोपः अस्ति। लता यथा दीर्घा भवति तन्वी भवति तथैव खड्गः अपि दीर्घः वर्तते लताकारः वर्तते। लताकारत्वात् मण्डलाग्रलतां मण्डलाग्ररूपां लतां करे कुर्वतः अथवा अत्र लता सदृशं मण्डलाग्रं करे हस्ते धारयतः यस्य राज्ञः समक्षं रिपुसेना पराङ्मुखी भवति सहसा भवति। हाँ, अत्र एवं वर्णितं वर्तते अयं राजा कुत्र मण्डलाग्रलतां करे करोति तो रणान्तःपुरे। रणं युद्धं रणः युद्धः एव वर्तते अन्तःपुरम्। अन्तःपुरे यथा सुख संचार योग्यता भवति राजा सुखेन विहरति तथैव रणेऽपि सुखेनैव विहरति।
तर्हि रणरूपे अंतःपुरे शुद्धान्ते राज्ञीनां निवासे मंडलाग्रलतां करे कुर्वतः करे हस्ते धारयतः राज्ञः या रससम्मुखी रसेन सम्मुखी वीररसेन योद्धुं सम्मुखे आगता या रिपुसेना वर्तते सा रिपुसेना सहसा पराङ्मुखी भवति। अत्र रणे अंतःपुरस्य आरोपः कृतः वर्तते। रणरूपे अंतःपुरे मयूरव्यंजकादिः समासः। तो राजा रणरूपे अंतःपुरे मंडलाग्रलतां करे धारयति। रिपुसेना रससम्मुखी रिपुसेना पराङ्मुखी भवति। अत्र वर्णनीयाः पदार्थाः त्रयः सन्ति। रणः अस्ति, उपमेयः वर्णनीयः प्रकृतः, एवं मंडलाग्रलता या वर्तते। मंडलाग्रलता इत्यत्र उपमित समासः एव समीचीनः, यतो हि कुर्वतः इति क्रीधातोः कर्मता लतायां न संभवति, अपितु लता सदृशे मंडलाग्रे। तल्लता सदृशं मंडलाग्रम करे कुर्वतः इत्यर्थः करणीयः। तो रणः वर्तते प्रकृतः, उपमेयः, मंडलाग्रलता वर्तते प्रकृता, एवं च रिपुसेना वर्तते प्रकृता। अत्र रणरूपे उपमेये अंतःपुरस्य आरोपः शाब्दः वर्तते। अंतःपुर शब्देनैव अत्र आरोपः कृतः, किन्तु मंडलाग्रलता का वर्तते? यदि रणः वर्तते अंतःपुरम् तर्हि मंडलाग्रलता का स्यात्? तर्हि अत्र आरोपः करणीयः नायिका। मंडलाग्रलता इति स्त्रीलिंगः शब्दः। अत्र स्त्रीत्वं यत् वर्तते मंडलाग्रलतायां, वस्तुतः स्त्रीत्वं मंडलाग्रलतायां लौकिकं स्त्रीत्वं नास्ति, अपितु व्याकरणशास्त्र दृष्ट्या शास्त्रीयं स्त्रीत्वं वर्तते। किन्तु काव्ये शास्त्रीय लौकिक स्त्रीत्वयोः अभेदेनैव ग्रहणं भवति। अतः मंडलाग्रलतायां स्त्रियाः आरोपः कस्याश्चन नायिकायाः आरोपः अर्थतः कर्तव्यः। पुनः मंडलाग्रलता वर्तते नायिका।
प्रतिनायिकायाः आरोपः रिपुसेनायाम् अत्र प्रतीयते। अत्र एवं भाति यथा कश्चित् नायकः काञ्चित् नायिकां स्वकरे करोति, करेण गृह्णाति तस्याः करं, तदा सा हृष्टा भवति। प्रतिनायिका या भवति तस्याः नायिकायाः विरोधिनी अन्या या नायिका भवति, सा तां नायिकां करग्रहणेन अनुगृहीतां राज्ञा अनुगृहीतां विलोक्य तेन राज्ञा सह रन्तुम् आगता अपि वीरता भवति। अत्र एवं कल्पयितुं शक्यते, कश्चित् नायकः वर्तते, तो नायकस्य समीपे काचन अन्या प्रतिनायिका रसेन श्रृंगाररसेन रत्या सम्मुखीभूता नायक समीपम आगता, किंतु नायकः तां प्रतिनायिकां न स्वीकरोति, नायिकायाः करं स गृह्णाति। तदा रसेन रत्या सम्मुखीभूता अपि असौ प्रतिनायिका रुष्टा सती, तस्मात् राज्ञः विमुखी भवति, निवर्तते। अतः अत्र अस्ति मंडलाग्रलता रूपां नायिकां रणरूपे अंतःपुरे करे कुर्वतः राज्ञः रससम्मुखी अपि रसेन, तो नायिका पक्षे रसेन रत्या श्रृंगारेण रंतुम सम्मुखीभूता, सेना पक्षे अर्थः भविष्यति रसेन उत्साहेन वीररसेन सम्मुखीभूता। रिपुसेना रूपा प्रतिनायिका परांगमुखी भवति। यदा राज्ञा रणरूपे अंतःपुरे मंडलाग्रलता रूपा खड्गलता रूपा नायिका करे गृहीता, तदा पूर्वं रससम्मुखी अपि रिपुसेना प्रतिनायिका परांगमुखी जाता इति अर्थः इति अर्थः यत्र अस्ति। तत्र रणे अंतःपुरस्य आरोपः अंतःपुर शब्देन बोधितः, अतः तत्र शाब्दः श्रौतः आरोपः वर्तते। किंतु मंडलाग्रलतायां नायिकायाः आरोपः रिपुसेनायां प्रतिनायिकायाः आरोपः अर्थसामर्थ्यात् निश्चीयते। अतः अत्र स्थानद्वये अर्थः आरोपः अस्ति। मम्मटेन
एतादृशम् उदाहरणम् अत्र प्रस्तुतं यत्र शाब्दः आरोपः एकः वर्तते, आर्थौ आरोपौ द्वौ स्तः। अतः शब्दारोपांशे शब्देन स्फुटतया आरोपस्य प्रतीयमानत्वात् अत्र रणे अंतःपुरारोपे एक देशे विशेष रूपेण रूपकं वर्तते, अन्यत्र तु अर्थ सामर्थ्यात् आरोपः निश्चीयते। किन्तु एतादृशानि बहूनि उदाहरणानि लभ्यन्ते यत्र शाब्दाः आरोपाः अनेके भवन्ति, अर्थः आरोपः एकः भवति। तत्र अर्थरूपे अंशे अर्थांशे विशेष रूपेण कल्पनीयत्वात् एक देश विवर्तित्वं ज्ञातव्यं भवति। अतः एक देश विवर्ति इति पदस्य द्विधा व्याख्यानं प्रस्तुतं व्याख्याकारैः। मम्मटस्य उदाहरणभूते श्लोके अंतःपुरे इत्यत्र अंतःपुरारोपरूपे अंशे एक देशे विशेष रूपेण एतत् अवयवी यत् वर्तते रूपकं तद् रूपकं वर्तते। एवं अत्र त्रयः आरोपाः रूपकम् अवयवी अस्ति, तस्य एते त्रयः अवयवाः। एतदेव वृत्तौ प्रतिपाद्यते। अत्र जत्सरणन्ते उर ए इति गाथायां रणस्य अंतःपुरत्वम् आरोप्यमानं यदस्ति तत्शब्दोपात्तम्, शब्देन उपात्तम् अस्ति। आरोप्यमानं शुद्धान्तरूपं राज्ञीनां निवासरूपः यः अर्थः स शब्देन उपात्तः। मण्डलाग्रलतायाः नायिकात्वं रिपुसेनायाश्च प्रतिनायिकात्वम् अर्थसामर्थ्यात् अवसीयते निश्चीयते इति एक देशे उक्त उदाहरणे शब्दरूपे एक देशे अर्थात शब्दोपात्तारोपांशे एक देशे विशेषेण वर्तनात् एक देश विवर्ति एतद् रूपकम् उच्यते। एवं सांगम यद् रूपकं भवति तत्र अंगैः सहितस्य अंगिनः अवयविनः उपमानस्य अभेदः वर्णितः भवति। एवं अंगैः सह अंगिनः आरोपः यत्र वर्ण्यते स अंगैः सह अंगिनः प्रकृते अंगैः सहिते प्रकृते आरोपः सांगम रूपकम् अस्ति। सांगस्य अंगिनः उपमानस्य सांगे अंगिनी उपमेये अभेदः
आरोपः इति पर्यवस्यति। तत्र आरोपः क्वचन शाब्दः एव भवति, क्वचन च शाब्दः अपि भवति। अर्थ सामर्थ्यात् निश्चीयमानत्वेन आर्थः अपि भवति। एवं सांगरूपकं काव्य प्रकाशे विवेचितं वर्तते। अतएव उक्तं सांगमेतत्, एतत् रूपकं सांगम वर्तते। तो एतत् इत्यस्य अर्थः उक्तद्विभेदम्। रूपकं सांगम सावयवम् अस्ति। एवं सांगम रूपकस्य भेदः, सांगस्य च द्विधा भेदः, द्वौ भेदौ। समस्त वस्तु विषय रूपः, एक देश विवर्ति रूपश्च। रूपकस्य द्वितीयः भेदः वर्तते निरंगः, निरंगम रूपकम्, यत्र अंगानां रूपणं न भवति, अपितु केवलस्य अंगिनः एव अंगिनी आरोपः अभेदः वर्ण्यते। तत् निरंगम रूपकम् अपि द्विधा भवति, शुद्धं माला च। अत्र शुद्धस्य उदाहरणं दीयते। निरंगम तु शुद्धं, यत्र एकस्मिन् उपमेये एकस्यैव उपमानस्य आरोपः भवति, एकस्मिन्नेव उपमेये एकस्य एव उपमानस्य अभेदः यः वर्तते, तद्रूपकं शुद्धम् उच्यते। निरंगम तु शुद्धम्। तत्र उदाहरणम् अस्ति। कुरंगी वांगानि स्तिमितयति गीतध्वनिषु यत् सखिं कांतो दन्तं श्रुतमपि पुनः प्रश्नयति यत् अनिद्रम यच्चान्तः स्वपिति तदहो वेद्म्यभिनवां प्रवृत्तोऽस्याः सेक्तुं हृदि मनसिजः प्रेमलतिकाम्। काचित् बालिका बाल्यावस्थां परित्यज्य यौवनस्य देहल्याः वा उपरि पदं दत्तं कयाचित् नायिकया। काचित् बाला बाल्यावस्थाम् अतीत्य यौवनावस्थां प्रविष्टा एव वर्तते। यौवनं यत् वर्तते तत् प्रकर्षेण प्ररूढं नास्ति, यौवनारम्भः वर्तते। यौवनस्य आद्याकृतिः यः प्रारम्भः स वर्तते, तस्याः अवस्थायाः अत्र वर्णनम् अस्ति। वर्तते मनसिजः यः वर्तते कामः, मनसि जातः मनसिजः मनोजः कामः, अस्याः प्रेमलतिकां सेक्तुं प्रवृत्तः। प्रेम एव वर्तते लतिका। प्रियस्य भावः प्रेम, प्रियत्वम्
इमनिच् प्रत्ययः भवति प्रियस्य प्रयादेशः तर्हि प्रियत्वं प्रेम अर्थात या रतिः उच्यते तब प्रेम एव वर्तते लतिका लता यथा तत्रापि ह्रस्वा अनुकंपनीया वा लता लतिका अस्ति लता शब्दात् कन् प्रत्ययः अत्र क प्रत्ययः वा अनुकंपायां ह्रस्वे वा स्वीकरणीयः तर्हि प्रेमयपि अतीव सूक्ष्मः इदानीं सूक्ष्मं वर्तते इदानीं अंकुरितम् एव वर्तते अथवा अंकुरितं भूत्वा किंचित अग्रे सरति तो प्रेम एव लतिका ताम प्रेम लतिकां सेक्तुं प्रवृत्तः कामः यः वर्तते स अस्यां जातां प्रेम लतिकां सेक्तुं प्रवृत्तः अत्रैव चतुर्थपादे उदाहरणम् अस्ति कामः प्रेमलतिकां सेक्तुं प्रवृत्तः अत्रापि प्रेम्नि लतिकायाः अभेदः अस्ति प्रेम वर्तते वर्णनीयत्वेन उपमेयं वर्तते प्रकृतं वर्तते तत्र लतिकायाः उपमानस्य अभेदः अत्र अस्ति वर्णितः प्रेम रूपां लतिकाम् इति मयूरव्यंजकादिः समासः स्वीकरणीयः यद्यपि अत्रापि वक्तुं शक्यते यत् उपमित समासः भवतु लतिका प्रेम लतिका इव तब प्रेम लतिकाम इव तो लतिका सदृशम प्रेम सेक्तुं प्रवृत्तः इत्यपि अर्थः कर्तुं शक्यते तो यदि उपमित समासः स्वीकरणीयः तदा तु उपमालंकारः यदा तु मयूरव्यंजकादिः स्वीकरणीयः तदा तु रूपकालंकारः यत्र भवति मम्मटस्य रूपकालंकारे एव तात्पर्यं वर्तते तत्र हेतुः अपि अस्ति सेक्तुं सेचन क्रियायाः कर्मत्वं सेचन क्रिया निरूपितं कर्मत्वं वस्तुतः उत्तर पदार्थे लतिकायामेव संभवति प्रेम्नि तु उपचरितं भवति अर्थात तत्र सेचनस्य लक्षणया प्रयोगः सेक्तुम् इति पदं प्रेम्नि लाक्षणिकं भवति किन्तु सेक्तुम् इति पदं लतिकायां वाचकं भवति तो सेचन क्रिया कर्मत्वं वस्तुतः अभिधया लतिकायामेव संभवति अतः उत्तर पदार्थस्यैव प्राधान्यात् अत्र उपमा स्वीकर्तुं न शक्यते रूपकम् एव अस्ति अस्याः हृदि मनसिजः प्रेमलतिकां सेक्तुं प्रवृत्तः इति निश्चीयते इति वदति कश्चन तत्र कथं निश्चीयते तत्र हेतुरूपेण त्रयः पादाः अत्र वर्णिताः सन्ति यथा मृगी
व्याधस्य गीतं शृणोति तदा स्वकीयानि सर्वाणि अंगानि निश्चलानि कृत्वा गीतं शृणोति, गीते निमग्ना भवति, असौ न जानाति। व्याधगीतिः एषा वर्तते। बधः स्यात्, अमङ्गलं स्यात्। तथैव एषा नायिका या वर्तते, यत्र कुत्रापि गीतं भवति, रमणीयं गीतं श्रूयते, तत्र सर्वाणि अंगानि निश्चलानि कृत्वा स्थिरानि कृत्वा तद् गीतिषु गीतध्वनिषु कर्णं ददाति। अतएव वर्णितं यस्मात् कुरंगी इव मृगनयना इव एषा नायिका यत् यस्मात् कारणात् गीतध्वनिषु अंगानि स्वकीयानि सर्वाणि करचरणादीनि कर्णादीनि अंगानि स्तिमितयति, स्तिमितानि करोति, निश्चलानि करोति। एतेन प्रतीयते यत् प्रेमांकुरः प्रेमलतिका या वर्तते सा मनसिजेन मालाकारेण सेक्तुं प्रारब्धायस्ति। प्रेमलतिका उत्तरोत्तरं वर्धमाना वर्तते। तस्याः एव प्रेमलतिकायाः कार्यं वर्तते गीतध्वनिषु स्वकीयानाम् अंगानां निश्चलीकरणम्। सा यदि स्वकीयस्य विवाहस्य वार्तां शृणोति, कान्तस्य वार्तां शृणोति, तर्हि कान्तस्यैव वार्तां श्रुतामपि पुनः पुनः सखीः प्रति पृच्छति कि स कीदृशः अस्ति, कथम् अस्ति। तो कथयति सा कान्तोदन्तं, कान्तस्य उदन्तः यः वर्तते, उदन्तः भवति वार्ता प्रवृत्तिः। तो वार्तां श्रुतम् अपि कान्तोदन्तं, यद्यपि तया पूर्वं बहुधा श्रुतं, तथापि श्रुतम् अपि कान्तोदन्तं पुनः पुनः सखीं प्रश्नयति, पृच्छति। कान्तोदन्तं प्रश्न विषयं करोति, अर्थात पृच्छति, प्रश्नं करोति इति प्रश्नयति, तत्करोति तदा चष्टे इति णिच। तो द्वितीयं कारणं दत्तं, यस्मात् कारणात् एषा श्रुतम् अपि कान्तोदन्तं सखीं प्रति पुनः पुनः पृच्छति। किंच रात्रौ एषा स्वपिति केवलं शय्यायां शयाना भवति, किंतु निद्रां न लभते। कि यच्च अंतःकरणे अनिद्रं स्वपिति, अर्थात निरंतरं ध्यायति, निद्रां विनायपि स्वापः वर्तते, ध्यानमग्नता। निद्रा नास्ति, तथापि तथा निद्रेव एकस्मिन् विषये स्वकीये कान्ते तस्य तन्मयता भवति। तो यच्च यस्मात् कारणात् अन्तः स्वकीये अंतःकरणे अनिद्रं यथा स्यात्, निद्रारहितं यथा स्यात्, तथा स्वपिति अर्थात तन्मयतां धारयति। एवं त्रिभिः कार्यैः एतत् सिद्धं भवति, अनुमीयते यत् मनसिजः यः वर्तते असौ अस्याः प्रेमलतिकां सेक्तुं प्रवृत्तः। एवं पद्यस्य अभिप्रायः, पद्यस्य व्याख्यान विशेषस्तु अत्र अभिप्रेतः नास्ति, किन्तु
प्रवृत्तोऽस्यासेक्तुं हृदि मनसिजः प्रेमलतिकां प्रेमलतिका इत्यंसे रूपकं वर्तते। अत्र प्रेम्णः यानि अंगानि भवन्ति तेषां चर्चा नास्ति। लतिकायाः अंगानि भवन्ति, यथा पत्राणि सन्ति, पुष्पाणि सन्ति, शाखाः सन्ति, तासां शाखानां पुष्पाणां तेषां वा अंगानाम् अत्र वर्णनं नास्ति। अतः अंगिन्याः लतिकायाः प्रेम्णि अत्र अभेदः अस्ति। अतः शुद्धं वर्तते। शुद्धमिति नाम्ना एतद् रूपकम् उक्तम्। माला रूपकं भवति यत्र एकस्मिन्नेव उपमेये एकस्मिन्नेव प्रकृते अनेकेषाम् उपमानानाम् अभेदः वर्ण्यते। यथा मालोपमायां भवति उपमेयम् एकं भवति, तस्मिन् उपमेय रूपे सूत्रे नाना उपमान रूपाणि सूत्राणि पुष्पाणि सूत्रितानि भवन्ति, ग्रथितानि भवन्ति। अतः मालोपमा उच्यते। माला रूपा उपमा। यथा मालायाम् एकमेव सूत्रं भवति, नाना पुष्पाणि भवन्ति, तथा मालोपमायामपि भवति। एवं मालारूपकं यत् भवति तत्र एकस्मिन्नेव उपमेये नाना उपमान रूपाणि यानि पुष्पाणि सन्ति, तेषाम् अभेदाः रूपाणि पुष्पाणि वा सूत्रितानि ग्रथितानि भवन्ति। तो नाना उपमानोपभेदाः पुष्पसदृशाः नाना उपमानोपभेदाः यत्र एकस्मिन्नेव उपमेये संबद्धाः भवन्ति, तत् मालारूपकम् उच्यते। एतदपि निरङ्गं वर्तते। अत्रापि सांगस्य उपमानस्य अथवा सांगानाम् उपमानानाम् अत्र अभेदः न वर्ण्यते। तो माला तु पूर्ववत् अर्थात मालोपमायाम् इव एकस्मिन् बहवः आरोपिताः यदा भवन्ति, एकस्मिन्नेव उपमेये यदि बहवः आरोप्यमानाः पदार्थाः तदा मालारूपकम्। अस्य उदाहरणम् अग्रे ददाति। सौन्दर्यस्य तरङ्गिणी इत्यादि। यत्र एकस्यामेव नायिकायां सौन्दर्यस्य तरङ्गिन्याः एवं तरुणिमोत्कर्षस्य हर्षोद्गमस्य कान्तेः कर्मणः नर्मरहसाम् उल्लासना वासभुवः एवं वक्रगिरां विधेः विद्यायाः अनवधि प्रावीण्य साक्षात् क्रियायाः पंचशिली मुखस्य कामदेवस्य बाणानां च अभेदः एकस्यामेव नायिकायाम् एते अभेदाः वर्णिताः सन्ति। एतद्विषये परस्मिन् दिने समासेन विधाय पुनः अग्रे विचारयिष्यते। अद्य एतावदेव।